व्यासद्भुतकर्मणः संहितां श्रोतुमिच्छामो धर्म्यां पापभयापहां। सूत उवाच, आद्यं पुरुषमीशानं पुरुषहूतं पुरुष्टुतं ऋतमेकाक्षरं ब्रह्म व्यक्ताव्यक्तं सनातनम् असच्च सच्चैव च यद्विश्वं सदसतः परं परावराणां स्रष्टारं पुराणं परमव्ययं मङ्गल्यं मङ्गलं विष्णुं वरेण्यमनघं शुचिं नमस्कृत्य ऋषिकेशं चराचरगुरुं हरिं महर्षेः पूजितस्येह सर्वलोके महात्मनः प्रवक्ष्यामि मतं कृत्स्नं व्यासस्यामिततेजसः अचक्षुः कवयः केचित् सम्प्रत्याचक्षते परे आख्यायन्ति तथैवान्ये इतिहासमिमं भुवि।